दक्षस्तीर्थात्त शास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं संपन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी विषग्वश्यो ज्ञापकः सत्त्ववानपि दक्षस्तीर्थात्त शास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं संपन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी विषग्वश्यो ज्ञापकः सत्त्ववानपि दक्षस्तीर्थात्त शास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं संपन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी विषग्वश्यो ज्ञापकः सत्त्ववानपि दक्षस्तीर्थात्त शास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं संपन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी विषग्वश्यो ज्ञापकः सत्त्ववानपि दक्षस्तीर्थात्त शास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं संपन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी विषग्वश्यो ज्ञापकः सत्त्ववानपि दक्षस्तीर्थात्त शास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं संपन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी विषग्वश्यो ज्ञापकः सत्त्ववानपि दक्षस्तीर्थात्त शास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं संपन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी विषग्वश्यो ज्ञापकः सत्त्ववानपि दक्षस्तीर्थात्त शास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं संपन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी विषग्वश्यो ज्ञापकः सत्त्ववानपि दक्षस्तीर्थात्त शास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं संपन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी विषग्वश्यो ज्ञापकः सत्त्ववानपि दक्षस्तीर्थात्त शास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं संपन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी विषग्वश्यो ज्ञापकः सत्त्ववानपि